वेधो हरीश्वर स्तुत्यां विहत्रीं विंध्यभूधरे हर प्राणेश्वरीं वंदे हंत्रीं विबुध विद्विषां अभ्यर्थनेन सरसीरुह संभवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीलां विश्वेश्वरी विपदपागमने पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री प्राग्निर्जरेषु निहितैर्निजशक्तिलेशैः एकी भवद्भिरुदिताखिल लोकगुप्त्यैः सम्पन्नशस्त्रनिकरा च तदायुधस्थैः माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलतनया तनुकान्तिसम्पत्कोशोदिता कुवलयच्छ विचारुदेहा नारायणी नमदभीप्सितकल्पवल्ली सुप्रीतिमावातु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीति यस्याः नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकाण्यखिलभूतहिताय यस्याः सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि ये वै प्रचित्तपुनरुत्थितशुम्भमुख्यैः दुर्भिक्षघोरसमयेन चकारितासु आविष्कृतास्त्रिजगदात्तिषु रूपभेदाः तैरम्बिका समभिरक्षतु मां विपद्भ्यः सूक्तं यदीयमरविन्दभवानिदृष्टम् आवर्त्य देव्यनुपदं सुरथः समाधिः द्वावप्यवापतुरभीष्टमनन्यलभ्यं तामादिदेवतरुणीं प्रणमामि देवीं माहिष्मतीतनुभवं च दुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदैः अष्टादशाहतनवाहतकोटिसङ्ख्यैः अम्बा सदा समभिरक्षतु मां विपद्भ्यः एतच्चरित्रमखिलं लिखितं हि यस्याः सम्पूजितं सदन एव निवेशितं वा दुर्गं च तारयति दुस्तरमप्यशेषं श्रेयप्रयच्छति च सर्वमुमां भजेतां यत्पूजनस्तुतिनमस्कृतिभिर्भवन्ति प्रीताः पितामह रमेशहरास्त्रयोऽपि तेषामपि स्वकगुणैर्ददतीं वपूंषि तामीश्वरस्य तरुणीं शरणं प्रपद्ये कान्तारमध्यदृढलग्नतया वसन्नाः मग्नाश्च वारिधिजले रिपुभिश्च रुद्धाः यस्याः प्रपद्यचरणौ विपदस्तरन्ति सा मे सदास्तु हृदि सर्वजगत्सवित्री बन्धे वधे महति मृत्युभये प्रसक्ते वित्तक्षये च विविधे च महोपतापे यत्पादपूजनमिह प्रतिकारमाहुः सा मे समस्तजननी शरणं भवानी बाणासुरप्रहितपन्नगबन्धमोक्षः तद्बाहुदर्पदलनादुषया च योगः प्राद्युम्निनादृतमलभ्यत यत्प्रसादात् सा मे शिवा सकलमप्यशुभं क्षिणोतु पापः पुलस्य तनयः पुनरुत्थितो माम् अद्यापि हर्तुमयमागत इत्युदीतं यत्सेवनेन भयमिन्दिरयावधूतं तामादिदेवतरुणीं शरणं गतोऽस्मि यद्ध्यानजं सुखमवाप्यमनन्तपुण्यैः साक्षात्तमच्युतपरिग्रहमाश्ववापुः गोपाङ्गनाः किल यदर्चनपुण्यमात्रात् सा मे सदा भगवती भवतु प्रसन्ना रात्रिं प्रपद्य इति मन्त्रविदः प्रपन्नान् उद्बोध्य मृत्यवधिमन्यफलैः प्रलोभ्य
बुद्ध्वा च तद्विमुखतां प्रतनं नयन्तीं आकाशमादिजननीं जगतां भजेतां देशकालेषु दुष्टेषु दुर्गा चन्द्रकला स्तुतिः सन्ध्ययोरनुसन्धेया सर्वापद्विनिवृत्तये।